స్టార్ట్ చేయమా. Hi, my name is Sri Samanvita. My mother's name is Gayatri. My father's name is Mallikarjuna. My teacher's name is Sudhavani ma'am. And today I'll be saying 16th chapter in memorization. Om Shri Paramatmane Namaha Atashodhasho Dhyayaha दैवासुरसम्पद्विभागयोगः श्रीभगवानुवाच अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः दानं धर्मश्च यज्ञश्च स्वाध्यायस्तपार्जवम् अहिंसा सत्यमक्रोधः त्यागशान्तिरपैशुनम् दया भूतेष्वलोलुप्त्वम् मार्दवम् ह्रीरचापलम् तेजः क्षमा धृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत दम्भो दर्भोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरीं दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता मा शुचः सम्पदं दैवीम् अभिजातोऽसि पाण्डव द्वौ भूतसर्गो लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जनाना विदुरासुराः न शौचं नापि चाचारः न सत्यं तेषु विद्यते असत्यमप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम् एतां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः काममाश्रित्य दुष्पूरं दम्भमानमदान्विताः मोहाद् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः चिन्तामपरिमेयां च प्रलयान्तमुपाश्रिताः कामोपभोगपरमाः एतावदिति निश्चिताः आशापाशशतर्बद्धाः कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् अन्यायेनार्थसञ्जयान् इदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुः हनिष्ये चापरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आद्योऽभिजनवानस्मि कोऽन्योऽस्ति सदृशो मया यक्षे दास्यामि मोदिष्ये इत्यज्ञानविमोहिताः अनेकचित्तविभ्रान्ताः मोहजालसमावृताः प्रसक्तः कामभोगेषु पतन्ति नरकेषु च आत्मसम्भावितास्तब्धाः धनमानमदान्विताः यजन्ते नाम यज्ञस्ते दम्भेन विद्धिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिताः मामापरदेहेषु प्रद्विषन्तोऽभ्यसूयकाः तानहं द्विजतः क्रूरान् संसारेषु नराधमां क्षिपं यजस्रमशुभान् आसुरीष्वेव योनिषु आसुरीं योनिमापन्नाः मूढा जन्मनि जन्मनि मामप्राप्यैव कौन्तेय ततो यान्ति परां गतिम् त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः माम कामलोभस्तथा लोभः
तस्मात् एतत्त्रयं त्यजेत् एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः आचरत्यात्मनः श्रेयः ततो यान्ति परां गतिं यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिं तस्मात् शास्त्रं प्रमाणं ते कार्यकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहर्हसि। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसम्पद्विभागयोगो नाम షోడశోऽధ్యాయः। హాయ్ సమన్విత, బాగా చెప్పానన్న. ఒక్కటి 11th లో చింతామ పరిమేయాంచ ప్రళయాంతాముపాశ్ర తా అనేది కొంచెం లాంగ్గా చెప్పాలి. అదొక్కటి సరే మిస్టేక్. 20 శ్లోకం మళ్ళీ చెప్పు నాన్న ఒక్కసారి. ఆసురీం యోని మాపన్నాహ చెప్పు. ఆసురీం యోనిమాపన్నాః మూఢ. మూఢ జన్మని జన్మని ఉమ్. మామప్రాప్యైవ కౌంతేయ తతో యాంతి ధమాం గతిం. యాంతి కాదు, తతో యాంత్య ధమాం గతిం. ఇందాక కూడా తతో అసలు తతో యాం యాంత్య చెప్పలేదు, తతో పరాం గతిం చెప్పినట్టున్నావు. ఇక్కడ కొంచెం కన్ఫ్యూజ్ అవుతుందిలే, కానీ అది గుర్తుపెట్టుకోవాలి. తతో యాంత్య ధమాం గతిం, అంతే. తతో అది చిన్నవి ఆ యాంత్య రెండు. సరే యాంత్య ధమాం గతిం. ఓకేనా? ఆ రెండే చిన్న మిస్టేక్స్, అవి కూడా కరెక్షన్ చేసుకోమా. ఏం లేదు, అదర్వైజ్ చాలా బాగా చెప్పావు, చాలా బాగుంది. గుడ్, కీప్ ఇట్ అప్. థ్యాంక్స్ ఆంటీ.